श्री आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन्वस्ता समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं सर्वं मङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेशा तेजस्वी रश्मिभावनः एष देव सुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्माश्च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो दनदः कालो यमः समोहपाम्पतिः पितरो वसवः सद्यः ह्यश्चिनो मरुतो मनुः वायुवर्णिर्भजा प्राणा ऋतुकर्ता पवाकरः आदित्यसविता सूर्यः खगपूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरितश्वसहस्राचिर् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भु त्वष्टा मातान अंशुमान् हिरण्यगर्भ शिशिर तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनाथस्तमो वेदी ऋग्यजुस्सामपारगः कनविष्टिरपामित्रो इन्दवीतिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशानन्दनमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाय त्रये नमः ज्योतिर्गणानां पतये धीनाधिपतये नमः जयाय जयभद्राय हैरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मातांडाय नमो नमः हमेशनाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुनायामितात्मने हितघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय
वग्नये विश्वकर्मणे नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्नेश वैभूतं तदेव सुदति बभुः पायतेश कपत्तेश वर्षत्तेश कपस्तिभिः एष सुप्तेषु जागर्ति भूद्रेषु परिनिष्ठितः एष हेवाग्निहोत्रं च फलं च वाग्निहोत्रिणां वेदाः चक्रतवश्चैव क्रतूनां फलमेव च हानि कृत्यानि लोकेषु सर्वैष रविः प्रभुः येन मापच्युकृत्येषु आन्तरेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशेषति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्ता युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्ता तदागस्त्यो जगामाचरगागतम् एतत् चित्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रेतात्मवान् आदित्यं प्रेक्षजप्त्वा तु परं हर्षवपाक्रमान् त्रिराजं निःसुजे भूत्वा धनुराधाय वीरवान् रावणं प्रेक्षशिष्टात्मा युद्धाय समुपगमत् सर्वज्ञेन महता वदेतस्य चितोऽभवत् अथ रवि रवदं निरीक्ष्य रामं मुदितमनः परमं बहिष्यमानः निशिशरपतिसंशयं निदित्वा सुरगणमध्यो गतो वचस्वरीति इति आदित्यहृदयं सम्पूर्णम्।